मंगलस्तोत्रम् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुताशनस्त्रिविक्रमो भानुसकश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो दधीचहि सगरः पुरूरवा शाकुन्तलयेयो भरतो धनञ्जयः रामत्रयं बेन्यभली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुरमरीचिरभृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुंगप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः केदारपम्पा सरसश्च नेमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च धूर्वासितपत्रचामरं मनहि प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले जदीवा सुमङ्गले प्रभातकाले च निपाविषेचने धर्मार्थकामाय जयाय भाषितं व्यासेन कुर्यातु मनोरथं हि तत् इति व्यासकृतं मंगलस्तोत्रम् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुताशनस्त्रिविक्रमो भानुसकश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो दधीचहि सगरः पुरूरवा शाकुन्तलयेयो भरतो धनञ्जयः रामत्रयं बेन्यभली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुरमरीचिरभृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची
सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुंगप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदारपम्पा सरसश्च नेमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च धूर्वासितपत्रचामरं मनहि प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहुतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले जदीवा सुमङ्गले प्रभातकाले च निपाविषेचने धर्मार्थकामाय जयाय भाषितं व्यासेन कुर्यातु मनोरथं हि तत् इति व्यासकृतं मङ्गलस्तोत्रम् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुताशनस्त्रिविक्रमो भानुशकश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो दधीचहि सगरः पुरूरवा शाकुन्तलयेयो भरतो धनञ्जयः रामत्रयं बेन्यभली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुरमरीचिरभृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवः भालमीकी कुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुंगप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदारपम्पा सरसश्च नेमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च धूर्वासितपत्रचामरं मनहि प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहुतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले जदीवा सुमङ्गले प्रभातकाले च निपाविषेचने धर्मार्थकामाय
जयाय जयाय भाषितं व्यासेन कुर्यातु मनोरथं हि तत् इति व्यासकृतं मङ्गलस्तोत्रम्।